ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य संज्ञाप्रकरणे भवामः। अस्मिन् प्रकरणे अस्य प्रकरणस्य अस्माभिः 49 पाठः अथवा 49 पाठः पठितः। तस्मिन् पाठे अस्माभिः तदन्तविधिम् आदाय विमर्शः कृतः। तत्रापि तदन्तविधेः निषेधः समासप्रत्ययविधौ प्रतिषेधः इति वार्तिकं यन्निषेधपरकं पठितं वर्तते तस्य वार्तिकस्य तत्र प्रवृत्तिः दृष्टा, उदाहरणानि दृष्टानि। तत्र विशिष्य तत्र प्रत्ययविधौ तदन्तविधिः न भवति इति विचारः गतपाठे प्रवृत्तः सौत्रनाडिः नाडायनः इति प्रयोगद्वयम् आश्रित्य। ततः परं प्रत्ययविधौ सर्वत्र निषेधः न अपेक्षितः, परन्तु क्वचित् तदन्तविधिः अपेक्षितः अपि तदन्तविधिः। अतः तदर्थम् अस्य द्वितीयस्य निषेधस्य अपि निषेधः अस्माभिः दृष्टः। सः निषेधः वार्तिकं भवति, उगिद्वर्णग्रहणवर्जम् इति। तत्र अस्माभिः पूर्वपक्षत्वेन दृष्टं यत् अतिपचन्ति इति तत्र यत् उगिदन्तं प्रातिपदिकं वर्तते तदन्तात् अपि प्रातिपदिकात् ङी प्रत्ययः अपेक्षितः। यदि तत्र नाम पचन्त् इति उगिदन्तात् ङी प्रत्ययं कुर्मः, अस्तु उगितश्च इत्यनेन सूत्रेण, परन्तु इदम् उगिदन्तं किं पचन्त इति, इदम् उगिदन्तं यस्य अन्ते वर्तते अतिपचन्त् इत्यस्य अन्ते भवति, तस्मादपि ङी प्रत्ययः अपेक्षितः। कुतः? यतः तथा प्रयोगः अपेक्षितः। परन्तु ङीप् इति प्रत्ययः वर्तते, प्रत्ययः अस्ति इति कृत्वा प्रत्ययग्रहणसामर्थ्यात् तत्र समासप्रत्ययविधौ प्रतिषेधः इत्यनेन वार्तिकेन तदन्तविधेः निषेधः प्राप्तः भवति। तथा सति तु अतिपचन्ति इति प्रयोगस्य सिद्धिः न स्यात् इत्येकम्। अपि च तत्र उक्तं दाक्षिः इत्यपि न सिद्ध्येत्। केन? अत इङ् इत्यनेन। कुतः? अत्र प्रत्ययविधिः अस्ति। कः सः प्रत्ययः? इञ इति प्रत्ययः। अतः इञ इति प्रत्यये कर्तव्ये तत्र निषेधः स्यात्, तदन्तविधेः निषेधः स्यात्। तदन्तविधेः निषेधे सति दक्ष इति अकारान्तात् इञ प्रत्ययः न स्यात्, दाक्षिः इति रूपं न सिद्ध्येत्। परन्तु तत्र परन्तु अ इत्यस्मात् एव तत्र इञ इति प्रत्ययः स्यात्। अ इत्यस्य अपत्यं पुमान् इहि इति स्यात्। दक्ष इत्यस्य अपत्यं दाक्षिः इति तु न स्यात्। कुतः? उभयत्रापि प्रत्ययविधिः अस्ति। उभयत्र नाम अतिपचन्ति इत्यत्रापि प्रत्ययविधिः वर्तते, दक्षः इत्यत्रापि प्रत्ययविधिः वर्तते। अतः प्रत्ययविधौ तदन्तविधेः निषेधकारणात् अत्र तदन्तविधिः न स्यात् इति। समीचीनम्। एवं तर्हि अत्र
तस्मिन् तस्य नाम प्रत्ययविधौ तदन्तविधेः यः निषेधः उक्तः तस्मिन् निषेधे अपि तस्य निषेधस्यापि कश्चन निषेधः उक्तः उगिदवर्णग्रहणवर्ज्यं नाम प्रत्ययनिषेधः अपि तत्रैव प्रवर्तनीयः यत्र उगितप्रत्ययप्रसङ्गः नास्ति अर्थात् उगितप्रत्ययप्रसङ्गे तु एवं खलु नाम उगिदन्तप्रसङ्गे तु नाम उगिदन्तात् यत्र प्रत्ययः विधीयते तादृशप्रसङ्गे तु तदन्तविधिः कर्तव्यः एव अपि च यत्र एकवर्णरूपः यः प्रत्ययः वर्तते उगिदवर्णग्रहणवर्जमिति उक्तं खलु नाम उक् इति यस्य सः उगिदन्तत्वम् अपि च तत्र एकवर्णरूपः यत्र प्रत्ययः वर्तते तस्मात् अपि नाम तादृशप्रत्यये कर्तव्ये अपि तदन्तविधिः भवत्येव तस्य निषेधः न प्रवर्तते इत्यर्थः इति अस्माभिः एतावान् विशेषः यः पठितः आसीत् नाम एतावान् पूर्वपक्षः यः पठितः आसीत् अद्य तु तस्य अस्माभिः निवारणं कर्तव्यं यद्यपि निवारणमपि जातमेव अस्ति तथापि अवशिष्टाः याः पङ्क्तयः व्याख्यायां च वर्तन्ते तासां समन्वयनं कृत्वा अत्र तदन्तविधिः भवत्येव इति प्रतिपादनीयम् अस्ति अपि च समासप्रत्ययविधौ इति तत्र प्रत्ययविधौ तदन्तविधेः निषेधः न सार्वत्रिकः तत्र स्थलद्वयं विहाय एव प्रत्ययविधौ तदन्तविधेः निषेधः भवति इति अस्माभिः अधुना प्रतिपादनीयम् अस्ति तत्र एवञ्च अस्य संज्ञाप्रकरणस्य 50तमः पाठः अथवा 50 पाठः आरब्धः भवति अस्माभिः अन्तिमा पङ्क्तिः पठिता आसीत् गतपाठे वर्णग्रहणं च वर्जयित्वा समासप्रत्ययविधौ इत्युक्तः प्रतिषेधो न भवति इति एवं खलु उक्तम् अतः पश्यन्तु तत्र अग्रे नाम एतत् गतपङ्क्तिः या अस्माभिः पठिता आसीत् सा पङ्क्तिः तु वार्तिकस्य सरलार्थः अस्ति तावदेव अन्यः सर्वोऽपि पक्षः विचारितः अग्रे पश्यन्तु अग्रे किं कथयति उगिदवर्णग्रहणे तु येन विधिः इति नाम येन विधिस्तदन्तस्य इति तदन्तविधिः अस्त्येव एवं खलु उगिदवर्णग्रहणे तु अत्र उगिदग्रहणे वर्णग्रहणे च इति एवं रीत्या विषयद्वयमस्ति अत्र इति स्मरन्तु अतः तत्र किं कथयति ततश्च अतिपचन्ति इत्यत्र उगिदन्तप्रातिपदिकान्तात् उगिदन्तं किम् अस्ति अतिपचन्ति इत्यत्र पचन्त् इति उगिदन्तत्वं वर्तते उगिदन्तप्रातिपदिकान्तं किं वर्तते उगिदन्तं यत् प्रातिपदिकं तत् प्रातिपदिकान्तं किं वर्तते नाम उगिदन्तं यत् प्रातिपदिकम् अस्ति तत् प्रातिपदिकं कस्य अन्ते वर्तते इति चेत् अतिपचन्त् इत्यस्य अन्ते वर्तते उगिदन्तं प्रातिपदिकं तच्च कथं वर्तते अस्माभिः तस्य मूलावस्थातः आरभ्य पच इति धातोः लट्लकारः तस्य स्थाने शत्रुप्रत्ययः इत्यतः आरभ्य एतावत्पर्यन्तं चिन्तनं कृतम् अस्ति भवद्भिः तत्सर्वं गतपाठे श्रुतं समीचीनं पुनः पङ्क्तिं पश्यन्तु ततश्च अतिपचन्ति इत्यत्र उगिदन्तप्रातिपदिकान्तात् उगिदन्तं प्रातिपदिकं किं पचन्त तर्हि उगिदन्तप्रातिपदिकान्तं किं नाम उगिदन्तं प्रातिपदिकं यद् वर्तते पचन्ते इति तद् यस्य अन्ते वर्तते तद् किं तद् अतिपचन्त इति वर्तते तस्मात् नाम प्रातिपदिकान्तात् उगितश्च इति ङीप् नाम तस्मात् प्रातिपदिकात् ङीप् इति प्रत्ययः सिद्धः भवति इत्यर्थः
अतः तत्र अतिपचन्ति इति प्रयोगः सिद्धः भवति इत्यर्थः। अग्रे कथयति। दाक्षिः इत्यत्र अवर्णान्तात् ञ च सिद्ध्यति इति। दाक्षिते उगिदवर्णग्रहणवर्जम् इति उक्तं खलु तत्र वार्तिके उगिदवर्णग्रहणवर्जम् इति। अत इञ कस्मात् प्रत्ययः विधीयमानः वर्तते? अ इति एकस्मात् वर्णात् प्रत्ययः विधीयमानः वर्तते। कः? इञ इति प्रत्ययः विधीयमानः वर्तते। अतः तत्र यत्र साक्षात् नाम यत्र उगिदन्तस्य निषेधः कृतः वर्तते अथवा तत्र नाम कस्यचित् वर्णग्रहणं कृत्वा अस्मात् प्रत्ययः भवतु इति निर्देशः कृतः वर्तते। यतः अतः इञ इति सूत्रे किम् उक्तमस्ति? अ इति वर्णः यस्य अन्ते वर्तते तादृशात् प्रातिपदिकात् प्रत्ययः भवतु। अतः एवं रीत्या एकं वर्णं गृहीत्वा यत्र सूत्रेण तत्र प्रत्ययविधानं कृतं भवति तत्र अपि तदन्तविधेः निषेधः न प्रवर्तते। अतः प्रत्ययविधौ तदन्तविधेः निषेधे कर्तव्ये इदम् अवधानम् अवश्यं कर्तव्यं। तत्र द्रष्टव्यं वर्णग्रहणपूर्वकं प्रत्ययविधानं वर्तते अतः यथा अस्ति अतः इञ, अथवा शब्दात् तत्र विधानं कृतं वर्तते प्रत्ययस्य। अत्र वयं पश्यामः अत्र शब्दात् कस्माच्चित् शब्दात् साक्षात् सूत्रेण प्रत्ययविधानं न कृतं वर्तते, परन्तु अतः इञ नाम आ इति नाम ह्रस्व अकारः अस्ति तस्मात् इञ इति प्रत्ययः भवति इति उक्तं वर्तते। अतः वर्णान्त अवर्णान्तात् नाम अतः इति तत्र उक्तम्। अतः अवर्णान्तात् इति दक्ष इति यत् प्रातिपदिकं वर्तते अवर्णान्तं तस्मात् अपि अत्र इञ इति प्रत्ययः भवति। अतः तत्र दाक्षिः इति प्रयोगः सिद्ध्यति इत्यर्थः। इति एतावान् विशेषः तत्र विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य इत्यस्मिन् सूत्रे वर्तते। एतं विशेषं भवन्तः बुद्धौ स्थापयन्तु। एतावान् विशेषः तत्र दृढतया अस्माकं बुद्धौ भवतु। यतः तदन्तविधिः यः वर्तते तेन तदन्तविधिना सह अन्या अपि शास्त्रीया व्यवस्था सम्बद्धा भवति। या अन्या शास्त्रीया व्यवस्था सम्बद्धा अस्ति तदन्तविधिना तस्याः अवगमनं तावत्पर्यन्तं न भवितुम् अर्हति यावत्पर्यन्तं तत्र वयं तदन्तविधिं सम्यक्तया न जानीयाम। समीचीनम्। अतः स्पष्टतया पुनः पुनः वा चिन्तनं कृत्वा अत्र अस्माभिः बुद्धौ विषयः स्थापनीयः भवति। तत्र एकः विधिः तदन्तविधेः अपवादविधिः भवति। यद्यपि सः विधिः अत्र न चर्चितः वर्तते, अग्रे चर्चयिष्यते, परन्तु सद्यः अहं किमर्थम् अत्र बलपूर्वकं कथयन्नस्मि यत् तदन्तविधिः अतीव यत्नेन अत्रैव स्पष्टीकर्तव्यः। एकवारं न स्फुटं यदि वारद्वयं ध्वनिं शृण्वन्तु अथवा पुस्तकं पठन्तु। वारद्वयं न श्रुतं यदि वारद्वयं पठनेन श्रवणेन न यदि स्पष्टता जाता 5 वारं वा पठन्तु 10 वारं वा पठन्तु, परन्तु विषयः अत्रैव स्पष्टीकर्तव्यः। तेन अग्रे लाभः भविष्यति। यतः अस्माभिः सन्धिप्रकरणे अस्य विधेः अपवादविधिः अपि कश्चन पठिष्यते। समीचीनं। सः अपवादविधिः कः भवति? सः अपवादविधिः भवति यस्मिन् विधिस्तदादावल्ग्रहणे इति एका परिभाषा। तया परिभाषया तदादिविधिः विधीयते। समीचीनं।
अनेन सूत्रेण किं विधीयते? तदन्तविधिः। तया परिभाषया अथवा यः सः नियमः वर्तते कः? यस्मिन् विधिस्तदादावल्ग्रहणे। तया परिभाषया अथवा तेन न्यायेन तत्र तदादिविधिः विधीयते। तदादिविधिः अस्माभिः पठिष्यते एत्येधत्यूट्सु। यद्यपि तत्र मूले तु न चर्चितं स्यात्, परन्तु व्याख्याता तत्र चर्चां करिष्यति, एवं खलु? अतः एत्येधत्यूट्सु इति सूत्रपठनवेलायाम् अपि च अन्यदपि एकं सूत्रं स्मरन्तु। वान्तो इ प्रत्यये इति च सूत्रपठनवेलायां विशेषेण अस्माभिः तदादिविधिः पठिष्यते। समीचीनं। साक्षात् तदन्तविधेः यः अर्थः भवति तस्य नाम कार्यं तत्सदृशं भवति, परन्तु अर्थः विपरीतः भवति। तदन्तविधौ विशेषणं तदन्तस्य बोधकः भवति, स्वस्य च बोधकः भवति। तदादिविधौ तु विशेषणं तदन्तस्य न तदादेः बोधकः भवति। अत्र किञ्चित् संक्षेपेण वदन्नस्मि, परन्तु श्रोतव्यमिदमपि अपेक्षितं। यद्यपि अत्र मूले न चर्चितम् अस्ति, न च व्याख्यायां चर्चितम् अस्ति, परन्तु अधुना किञ्चित् शृण्वन्ति यदि अग्रे सरलता भविष्यति। समीचीनं। यस्मिन् विधिस्तदादावल्ग्रहणे इति, नाम यस्मिन् विधिः तदादौ अल्ग्रहणे इति अस्ति वचनम् एकं, परिभाषा। समीचीनम्। अस्य एषा परिभाषा अग्रे यत्र आगमिष्यति मूले तत्रैव द्रक्ष्यामः। सद्यः इदं शृण्वन्तु यत् तदन्तविधेः अपवादविधिः एषः भवति, अपि च एषः विधिः तदादिविधिः इत्युच्यते इत्यपि स्मर्तव्यं। कः विधिः एषः? तदादिविधिः। तत्र विशेषणं तदन्तस्य संज्ञा स्यात् इति अस्माभिः पठितम्, उदाहरणानि अपि दृष्टानि। स्वस्य च रूपस्य इत्यपि दृष्टम्, उदाहरणानि अपि दृष्टानि। अत्र तु विशेषणं विशेष्यशब्दः अपि अपेक्षितः, विशेषणशब्दोऽपि अपेक्षितः, तदा एव तदादिविधिः अपि सम्भवति। परन्तु अत्र विशेषणं तदन्तस्य ग्राहकम् अथवा तदन्तस्य बोधकं न भवति, अपि तु तदादेः बोधकं भवति। नाम तद्विशेषणं यस्य शब्दस्वरूपस्य आदौ भवति तस्य बोधनं कारयति। एतावता तु विशेषणं तदन्तस्य बोधनं कारयति स्म, परन्तु यस्मिन् विधिस्तदादावल्ग्रहणे इत्यनेन विशेषणं तदादेः बोधनं करोति इति तत्र अर्थः भविष्यति। उदाहरणाय अहं वदामि। वान्तो इ प्रत्यये इति एकं सूत्रं। तेन किमुच्यते? यकारादौ प्रत्यये परतः ओ इत्यस्य अवादेशः भवति। सामान्येन वदन्नस्मि, उदाहरणमपि अत्र उपस्थापयन्नस्मि। गव्यम् इति उदाहरणमस्ति। गो इति शब्दात् गोपयसोर्यत् इत्यनेन सूत्रेण यत् इति प्रत्ययः क्रियते, तस्य य इति अवशिष्यते। अतः गो य इत्यवस्थायाम् एषः गो इत्यत्र विद्यमानः यः ओ इति वर्णः अस्ति खलु, तस्य ओ इति वर्णस्य स्थाने अवादेशः क्रियते। अतः ग अव य गव्य इति रूपं सिद्धं भवति। सूत्रं पश्यन्तु। वान्तो यि प्रत्यये, तत्र यि इति पदम् अस्ति खलु, य इति व्यञ्जनरूपस्य वर्णस्य सप्तमी विभक्तेः एकवचनं भवति। किं? यि इति। तस्मात् अर्थः स्वीक्रियते। कः अर्थः स्वीक्रियते? यकारादौ प्रत्यये परतः, अथवा यकारादौ प्रत्यये इति तु साक्षात् सूत्रे एव अस्ति। यकारादौ परतः कथं?
तत्र सूत्रे विशेष्यपदमस्ति प्रत्ययः, सप्तम्यन्तं वर्तते। कीदृशः प्रत्ययः इति चेत् य-रूपः प्रत्ययः। तर्हि तत्र विशेष्यपदं लब्धं प्रत्यय इति, विशेषणमपि लब्धं य इति, साक्षात् तथा यथा एरचित्यत्र इ इति विशेषणं लब्धम् आसीत्। धातोः इति तत्र अनुवृत्त्या आगतः विशेष्यः, अत्र तु विशेष्यः सूत्रे एव अस्ति प्रत्यय इति, अनुवृत्तेः अपेक्षा नास्ति। अतः तत्र यकारादौ प्रत्यये परतः अथवा यकारादौ प्रत्यये सप्तमी अस्ति, नाम तादृशः प्रत्ययः यदा परे भवति यस्य आरम्भे य इति वर्णः भवति। यथा गोशब्दात् यत् इति प्रत्ययः विहितः, तस्य त वर्णस्य इत संज्ञा भवति, य इति अवशिष्यते। अतः तत्र गो य गव्य गव्य इति सिद्ध्यति, सुअं गव्यम् इति। परन्तु पश्यन्तु, विशेष्यपदम् अस्ति प्रत्यय, प्रत्यये इति सप्तम्यन्तं, विशेषणपदम् अस्ति यि इति सप्तम्यन्तं। तर्हि विशेष्य विशेषणभावे लब्धे तदन्तविधिना खलु भाव्यं। तर्हि सूत्रार्थः अपि यकारादौ प्रत्ययपरे गो इत्यस्य स्थाने अवादेशः भवति इति न स्यात्, परन्तु कः स्यात्, यकारान्ते प्रत्यये परे गोशब्दस्य अवादेशः स्यात्। तथा चेत् गव्यम् इत्यस्य सिद्धिः न भविष्यति, अनिष्टता भविष्यति वा न वा। यतः यत् इति प्रत्ययः यकारान्तः नास्ति एव, सः तु अकारान्तः अस्ति। तकारस्य इति संज्ञानन्तरं य इति अवशिष्यते, असहितः य इति अवशिष्यते, एवं खलु। अतः अत्र तदन्तविधिः प्राप्तः भवति, परन्तु तस्य एव अपवादरूपा परिभाषा एषा पठ्यते, यस्मिन् विधिस्तदादावल्ग्रहणे। यस्मिन् इत्यनेन तत्र सप्तम्यन्तस्य निर्देशः भवति। यस्मिन् विधिः नाम सप्तम्यन्तम् आदाय, सप्तम्यन्तं पदम् आदाय यत्र विधिः क्रियते, तदादौ अल्ग्रहणे, नाम तत्र अल्ग्रहणे सति इ इत्यत्र एकः अल् य इति गृहीतः वर्तते, सप्तम्यन्तः च सः। तत्र तदादौ नाम तदादिविधिः कर्तव्यः, नाम तदादेः ग्रहणं भविष्यति, न तु तदन्तस्य ग्रहणं भविष्यति। अतः तत्र परन्तु एतत् क्व यत्र विधिः सप्तम्यन्तं पदम् आदाय विहितः वर्तते, नान्यत्र इत्यपि स्मरन्तु। अतः तदादिविधिः भविष्यति वा न वा इत्यत्र इति निर्णयात् पूर्वं तत्र मनसि अवधारणीयं यत् अत्र सप्तमी विभक्तिः अस्ति वा न वा, अथवा सप्तमी विभक्तिम् आदाय विधिः यदि क्रियमाणः वर्तते, अत्र वान्तोयि प्रत्ययेन कः विधिः, वान्तादेशविधिः क्रियमाणः वर्तते, परन्तु सप्तम्यन्तस्य निर्देशमादाय। अतः सप्तम्यन्तं यदि अस्ति तर्हि निश्चयेन अवगच्छन्तु, तत्र नाम तदन्तविधिः न भविष्यति, तदादिविधिः भविष्यति। तदन्तविधिः प्राप्तः अवश्यं भविष्यति, परन्तु तस्य अपवादः तत्र यस्मिन् विधिस्तदादावल्ग्रहणे इति तत्र अवगन्तव्यः। अतः वान्तोयि प्रत्यये इत्यस्य सूत्रार्थः यकारादौ, नाम यकारः आदौ अस्ति यस्य प्रत्ययस्य, तस्मिन् प्रत्यये परतः गोशब्दस्य ओ इत्यस्य अवादेशः भवति। यदि अयम् अपवादः नोक्तः स्यात् तर्हि तु अत्रापि तदन्तविधिः स्यात्, तेन अनिष्टता स्यात्, गो य इत्यवस्थायाम् अवादेशः एव न स्यात्, एवं किल। अतः तदन्तविधिम् अपि अवश्यं बुद्धौ स्थापयन्तु, क्षन्तव्यः, तदादिविधिम् अपि अवश्यं बुद्धौ स्थापयन्तु। तदन्तविधेः सम्यक् अवगमनं कृत्वा तदादिविधेः अपि अस्माभिः बुद्धौ परिचयः अत्रैव स्थापनीयः। उदाहरणमपि दत्तं मया, सूत्रमपि उक्तम्, अपेक्षितं यदि तत्र गत्वा पश्यन्तु। एवमेव वान्तोयि प्रत्यये इति सूत्रम् एकवारं दृष्ट्वा ततः परं एतत् पश्यन्तु, एत्येधत्यूट्सु, तत्रापि सूत्रार्थः अवर्णात् एजाद्योः, एत्येधत्योः, तत्र एजाद्योः इति
सूत्रार्थः क्रियते। किमर्थम् एजन्तयोः इति सूत्रार्थः न क्रियते, किमर्थम् एजाद्योः इत्येव सूत्रार्थः क्रियते। अतः तत्रापि सप्तम्यन्तेन विधिः क्रियमाणः, सप्तम्यन्तपदमादाय विधिः क्रियमाणः वर्तते। अतः तत्रापि तदन्तविधिं प्रबाध्य तदादिविधिः प्रवर्तते इति अस्माभिः तत्र ज्ञातव्यम्। समीचीनम्। तर्हि एतावान् विशेषः सद्यः अग्रिमस्य ग्रन्थस्य अवगमनाय तदन्तविधिम् आदाय यः अपेक्षितः आसीत् सः सर्वोऽपि भवतां पुरतः अत्र उक्तः। सम्यक्तया अत्रैव अयं विषयः दृढः कर्तव्यः इति पुनः पुनः उच्यते। अग्रे अतीव सरलता भविष्यति भवतां, झटिति शास्त्रं धावयिष्यति, बुद्धौ प्रवेक्ष्यति। भवतु। ततः एतावता येन विधिस्तदन्तस्य इति सूत्रस्थः विषयः समाप्तः भवति। इदानीं वयं सम्पन्नः भवति। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं वर्तते विरामोऽवसानम् इति। प्रथमाध्यायस्य चतुर्थपादस्य 10+100तमं सूत्रं भवति। एवं किल? सूत्रे तत्र पदद्वयं भवति। विरामः इति एकं पदं वर्तते, द्वितीयं पदं भवति अवसानम् इति। विरामः इति प्रथमाविभक्तेः एकवचनं भवति। अवसानम् इति अपि प्रथमाविभक्तेः एकवचनं भवति। समीचीनं। प्रथमाध्यायस्य चतुर्थपादस्य अन्तिमं सूत्रं भवति, अथवा प्रथमाध्यायस्य अन्तिमम् इदं सूत्रं वर्तते। समीचीनम्। अवसानम् अतः अवसाने एव उक्तं। नाम अध्यायस्य अवसानं, पादस्यापि अवसानम्, अतः अवसाने एव उक्तं। तत्रापि ऋषिः स्वतन्त्रः, सः यत्र इच्छति तत्र स्वकीये तत्र शब्दानुशासने स्व इच्छया शब्दानाम् अनुशासनं वक्तुं कर्तुं वा शक्नोति। भवतु। सूत्रस्य अर्थः पठिष्यते अस्माभिः। सामान्येन सूत्रस्य अर्थः तु ज्ञायते। नाम यः विरामः अस्ति सः अवसानम् इत्युच्यते इति। लोके कदाचित् अवसानं भिन्नं भवति। शास्त्रे तावत् अस्य उच्यमानस्य अवसानस्य यद्यपि अर्थे समानता वर्तते, परन्तु अत्र कस्यां दशायाम् अवसानत्वं गम्यते इति ज्ञातव्यम् अस्ति। सामान्येन विरामः अवसानं भवति, तावदेव। विरमणं विरामः तत्सर्वं कथयिष्यते, अस्माकं कृते बोधयिष्यते। प्रविशन्तु व्याख्यां। किं कथयति? विरम्यते अस्मिन् इति विरामः। यस्मिन् विरामः क्रियते, नाम यस्मिन् विरम्यते सः विरामः भवति इति। खलु? विरामः नाम तत्र कस्याश्चित् गतेः अभावः अथवा क्रियायाः अभावः, तदपि अग्रे वक्ष्यति। कथयति सामीपिके अधिकरणे घञ् इति। नाम अत्र अधिकरणार्थे घञ् प्रत्ययः वर्तते। तत्रापि कीदृशे अधिकरणे? सामीपिके अधिकरणे। नाम समीपस्थम् एव अधिकरणं यद् विवक्षितं भवति, यदा विवक्षितं भवति तादृशे सामीपिके अधिकरणे अत्र घञ् प्रत्ययः। कस्मात्? कस्याः प्रकृतेः, अर्थात् कस्मात् शब्दात् इति चेत् रम् इति धातुरूपात् शब्दात्। नाम रम् इति धातोः, रमु इति रम् इति अवशिष्यते। वि उपसर्गपूर्वकश्च सः वि रम् घञ्। सामीपिके अधिकरणे घञ् केन इति तु सर्वं वयम् अग्रे
कृत्सु पठिष्यामः, कृदन्तप्रकरणे स्फुटीकरिष्यामः। अस्तु, का स्थितिः जाता? वि रं घञ्, घञः अ अवशिष्यते, वि रम् अ इति। वि रम् अ इत्यवस्थायाम् अत उपधायाः इत्यनेन रम् इत्यत्र उपधावर्णः यः वर्तते रेफोत्तरवर्ती अ, उपधावर्णः उपधासंज्ञा कस्य भवति इति अलोन्त्यात् पूर्व उपधा इति सूत्रपठनसमये वयं ज्ञास्यामः। भवतां पूर्वपरिचयः अपि स्यात्। उपधा दीर्घे सति वि राम अ मेलनेन विराम इति शब्दः सिद्धः भवति। समीचीनं। सुसस्यऋत्विसर्गे सति विरामः इति तस्य सिद्धिं कथितवान्। अग्रे कथयति, विरमणं क्रियायाः अभावः। नाम विरामः, विरामः अर्थात् विरमणं, विरमणम् इत्यत्र ल्युट् प्रत्ययेन निर्देशः कृतः अस्ति, तावदेव अर्थः समानः। यथा सामीपिके अधिकरणे तत्र घञ् अवशिष्टः, तादृशे एव घञ् विहितः, तादृशे एव अर्थे ल्युटम् अपि पश्यन्तु। कथं केन तत्तु सर्वम् अग्रे भविष्यति इत्युक्तमेव। एतत् सर्वमपि किमर्थम् उच्यमानं वर्तते? सूत्रस्य अर्थः सम्यक्तया अस्माकं स्फुटः स्यात्, एतदर्थम्। किं कथितवान्? विरमणं क्रियायाः अभावः। कस्याश्चित् क्रियायाः अभावः विरमणं भवति। स्टाप् अथवा फुल् स्टाप् इति वा लेखनसमये वयं स्टाप् अथवा विरामं वा अर्धविरामं वा स्थापयामः। तत्र तु स्वरूपं तत्र कल्पितं वर्तते लेखनसमये। पूर्णविरामस्य चिह्नम् इदम्, अर्धविरामस्य चिह्नम् इदं, परन्तु वस्तुतः विरामः अस्ति कः? विरमणं, विरामः नाम विरमणं, विरमणं नाम क्रियायाः अभावः, विरामो नाम क्रियायाः अभावः इत्यर्थः। समीचीनम्। ततः अग्रे कथयति, सः च, स च, तत्र सन्धिः अस्ति, स च शब्दशास्त्रप्रस्तावाद् वर्णानाम् उच्चारण अभावात्मक इति लभ्यते। इदानीं सन्धिसहितं पठामि। सः च, सः कः? विरामः, सः विरामः च शब्दशास्त्रप्रस्तावात्, नाम अत्र अस्माभिः शब्दशास्त्रे विरामचर्चा क्रियमाणा वर्तते। अतः एषः विरामः क्वत्यः विरामः अवगन्तव्यः, नाम शब्दशास्त्रे चर्च्यमानः विरामः एषः अवगन्तव्यः। शब्दशास्त्रे आचर्यमाणा या क्रिया, तस्याः विशिष्टायाः कस्याश्चित् क्रियायाः अभावः शब्दशास्त्रे अवगन्तव्यः। शब्दशास्त्रसम्बद्धः अयं विरामः अवगन्तव्यः इति कथयति। शब्दशास्त्रप्रस्तावात् नाम शब्दशास्त्रे वयं स्मः, शब्दशास्त्रे एषा विरामचर्चा क्रियमाणा वर्तते, नाम अत्र शब्दशास्त्रस्य प्रस्तावः वर्तते। अतः कृत्वा अत्र लौकिकः विरामः, लोके विद्यमानायाः कस्याश्चित् क्रियायाः विरामः यः भवति, सः अत्र अवसानसंज्ञकः भवति इति न। अत्र तु शब्दशास्त्रप्रस्तावात् वर्णानाम् उच्चारण अभावात्मकः इति लभ्यते। तर्हि शब्दे शब्दाः कैः निर्मीयन्ते चेत् वर्णैः निर्मीयन्ते। नाम वर्णानां सङ्घातः शब्दः, शब्दानां सङ्घातः वाक्यं, सङ्घातो नाम समूहः। एवं खलु? अतः अत्र वर्णानाम् उच्चारण अभावात्मकः, नाम वर्णानाम् उच्चारणविषयः यः वर्तते तस्य उच्चारणस्य अभावः, उच्चारणस्य वा लेखनस्य वा अभावः यः वर्तते, सः अभावः एव अत्र विरामः इत्युच्यते। समीचीनम्। अग्रे कथयति, तथा च यस्मिन् वर्णे उच्चारिते सति, नाम यस्मिन् वर्णे उच्चारिते सति, नाम यस्य वर्णस्य वयम् उच्चारणं कुर्मः तस्मिन् उच्चारिते सति अव्यवहितोत्तरकाले, नाम ततः साक्षात् अव्यवहितोत्तरकाले, नाम तस्मात्
यः अग्रिमः कालः वर्तते तस्मात् उत्तरे नाम तस्मात् परतः यः कालः वर्तते अथवा तस्मात् अनन्तरं यः कालः वर्तते, कस्मादनन्तरं यः वर्णः अस्माभिः उच्चारितः तस्य वर्णस्य उच्चारणानन्तरं यः कालः वर्तते सः अव्यवहितः स्यात्। नाम तत्र व्यवधानं न स्यात् किमपि। अव्यवहितोत्तरकाले वर्णान्तराणाम् उच्चारणाभावः, नाम तत्र कश्चन वर्णः उच्चारितः, साक्षात् तदनन्तरं कस्यचित् वर्णस्य सर्वथा उच्चारणस्य अभावः अस्ति, अन्यः वर्णः तत्र नोच्चार्यते, तादृशः उच्चारणस्य अभावः, सः अन्त्यवर्णः, नाम कः अन्त्यवर्णः? यः वर्णः अस्माभिः उच्चारितः सः अन्त्यवर्णः अवसानसंज्ञकः इत्यर्थः फलति। यथा अधुना अहम् उच्चारयामि अ इति वर्ण उच्चारणसमनन्तरमेव मया किमपि अन्यः वर्णः नोच्चार्यमाणः वर्तते, अतः एषः अ इति अवसानसंज्ञकः भवति। अत्रैव अवसानं वर्तते, सः अन्त्यवर्णः अवसानसंज्ञकः इत्युक्तं खलु। कुतः? यतः विरामः तत्र जातः, तस्य वर्णस्य उच्चारणानन्तरम् उच्चारणक्रियायाः विरामः जातः, अतः सः अन्त्यवर्णः अवसानसंज्ञकः भवति, अवसानसंज्ञकः इत्यर्थः फलति। नाम एषः आहत्य अत्र अर्थः फलितः भवति सूत्रस्य तदभिप्रेत्य व्याचष्टे। अतः तदिदं सर्वं मनसि कृत्य अथवा तत् अभिप्रायं स्वीकृत्य व्याचष्टे नाम व्याख्याति। किं व्याख्याति? वर्णानाम् अभावः अवसानसंज्ञः स्यात्। व्याचष्टे उक्तवान् खलु व्याख्याता, वर्णानाम् इत्यादिना अर्थात् मूलं पश्यन्तु इति। तत्र किमुक्तं? वर्णानाम् अभावः अवसानसंज्ञः स्यात् इति, एवं खलु। अतः तदेव यस्मिन् वर्णे उच्चार्यते सति तदव्यवहितोत्तरकाले वर्णान्तराणाम् उच्चारणाभावः सः अन्त्यः वर्णः, नाम यस्मात् अनन्तरम् अन्यस्य वर्णस्य उच्चारणस्य अभावः वर्तते, तस्य का संज्ञा भवति? अवसानसंज्ञा भवति। नाम तदेव अवसानम् इत्यर्थः फलति। अस्तु, तर्हि सूत्रार्थः मूले कः दृष्टः अस्माभिः? वर्णानाम् अभावः अवसानसंज्ञः स्यात् इति। तत्र भवतां व्याख्यात्रा एतावत्पर्यन्तं यद्व्याख्यातं, नाम एषा पङ्क्तिः या उक्ता खलु, तथा च यस्मिन् वर्णे उच्चारिते सति अव्यवहितोत्तरकाले इत्यादि, तत्र किं कथयन् अस्ति? सः अन्त्यः वर्णः अवसानसंज्ञकः इत्यर्थः फलति। तथा व्याख्याने अपि च मूले यः सूत्रार्थः उक्तः, वर्णानाम् अभावः अवसानसंज्ञः भवति, अवसानं संज्ञा यस्य सः अवसानसंज्ञः इति खलु उक्तं। तर्हि तत्र नाम सूत्रे तु कस्यचित् वर्णविशेषस्य अवसानसंज्ञा न उच्यते खलु। व्याख्याता तु किं व्याख्यातं पूर्वं? नाम सः अन्त्यः वर्णः अवसानसंज्ञकः इत्यर्थः फलति। सूत्रे तु उच्यते वर्णानाम् अभावः अवसानसंज्ञः भवति इत्युच्यते। अतः कश्चन भेदः दृश्यते व्याख्यात्रा यदुक्तम् अपि च मूले यथा सूत्रार्थः वर्तते तत्र च। सूत्रे तु वर्णानाम् अभावः एव अवसानसंज्ञकः वर्तते। एतेन तु उच्यमानं वर्तते यस्मात् वर्णात् अनन्तरं साक्षात् कस्यचित् वर्णस्य उच्चारणस्य अभावः भवति, सः अन्त्यः वर्णः अवसानसंज्ञकः भवति इति। अस्तु, तत्र वस्तुतः सूत्रार्थे अत्र पक्षद्वयम् अस्ति। नाम द्विविधः सूत्रार्थः अत्र भवति लक्ष्यस्य साधनदृष्ट्या। लक्ष्यसाधनदृष्ट्या द्विविधः सूत्रार्थः सम्भवति। सद्यः
अत्र एकम् वा उदाहरणद्वयं दृष्ट्वा वयम् इतः अग्रे व्याख्यायां प्रवेक्ष्यामः। वर्णानाम् अभावः अवसानसंज्ञा भवति इत्येव चिन्तयन्तु। नाम वर्णानां यत्र अभावः न भवति। यथा गच्छति रामः अथवा रामः गच्छति। गच्छति रामः, रामः गच्छति समानः एव विषयः। गच्छति रामः इत्यत्र रामशब्दात् सुप्रत्ययः, रामसु, तस्य स्थाने रेफः ससजुषोरु इत्यनेन राम र। ततः खरवसानयोः विसर्जनीयः इत्यनेन तत्र विसर्गः क्रियते। तेन किमुच्यते? खरि अवसाने च यः रेफः, नाम खरिपरतः यः रेफः अथवा अवसाने यः रेफः, तस्य विसर्गः भवति। नाम अस्मात् रेफात् परतः अथवा खर् अपेक्षितः अथवा अयं रेफः अवसाने अपेक्षितः। अवसाने नाम तदेव विरामावस्थायाम् अपेक्षितः, नाम यस्मात् परतः वर्णानाम् अभावः अस्ति। तर्हि गच्छति रामः इत्यत्र परतः वर्णानाम् अभावः अस्ति एव खलु। अतः अवसानत्वम् अत्र वर्तते, अतः अस्य स्थाने विसर्गः भवति। गच्छति रामः इति सिद्ध्यति। समीचीनं। रामः गच्छति एवं यदि वदामः तदापि रामः इत्यस्य पदस्य परिधौ रामसु, रामरु, रामर अर्थात् सुप्रत्ययः ससजुषोरुः तस्य रु इत्यस्य उकारसहितसंज्ञत्वात् रामर इत्यवस्थायां तत्र रामः गच्छति इत्यवस्थायामपि एषः रेफः अवसानापन्नः एव, नाम अवसाने एव अस्ति। कुतः? अग्रे अस्ति गच्छति। गच्छति खर प्रत्याहारे अन्तर्भवति वा? न खलु। गच्छति तु खरः बहिः भवति, अतः खरिपरतः रामरु गच्छति इत्यत्र खरपरतः अस्ति, अतः रेफस्य विसर्गः भवति इत्यपि वक्तुं न शक्नुमः। तर्हि किं वक्तव्यं? नाम रामः इत्यस्मै पदाय तु अत्र रेफः अवसाने एव अस्ति, ततः परं वर्णानाम् अभावः अस्ति। आम्, गच्छति इत्यस्य गकारः तु अन्यस्य पदस्य आरम्भस्थः वर्णः वर्तते, एवं खलु। सः तत्र रामरु रेफात् परः वर्तते इति वक्तुं न शक्यते, न वा? कुतः न वक्तुं शक्यते? यतः तत्र मध्ये किञ्चित् व्यवहितकालोत्तरता भवति। कस्मिंश्चित् वर्णे उच्चार्यते सति अव्यवहितोत्तरकाले एव, नाम कथञ्चित् मध्ये व्यवधानं न भवेत्। अत्र तु रामऋ पुनः कश्चन भागः मध्ये त्यज्यते, गच्छति इति वदामः, न वा? अतः अवसाने तत्र रेफः अस्ति, तस्य रेफस्य विसर्गः भवति इति अवसानसंज्ञायाः फलम् अथवा प्रयोजनं मया एकेन उदाहरणेन भवतां पुरतः उपस्थापितम्। इदानीं व्याख्यायां यः विचारः क्रियमाणः वर्तते तं विचारमपि द्रक्ष्यामः। अपि च अन्यानि अपि प्रयोजनानि सन्ति। वावसाने इति विकल्पेन चर्त्वं विधीयते। एवमेव अवसानशब्दः यत्र यत्र पठिष्यते तत्र विरामोवसानम् इति पुरस्कृत्य अस्माभिः विमर्शः कर्तव्यः। भवतु। तर्हि वयं चर्चां कुर्वन्तः आस्म यत् सूत्रे तु उक्तं वर्णानाम् अभावः अवसानसंज्ञः इत्युक्तं। व्याख्यात्रा किम् उक्तं नाम यस्मिन् वर्णे उच्चारिते सति अव्यवहितोत्तरकाले वर्णान्तराणाम् उच्चारणाभावः, सः अन्त्यः वर्णः अवसानसंज्ञकः भवति। सः वर्णस्य कृते एव अवसानसंज्ञकः अयम् इति कथयन् अस्ति, परन्तु सूत्रार्थं दृष्ट्वा तु वयम् एवं जानन्तः स्मः यत् वर्णानाम् अभावः एव अवसानसंज्ञकः भवति इति। भवतु। अत्र व्याख्यात्रा अग्रे सूत्रस्य अर्थपक्षे नाम अर्थकरणे द्विविधः पक्षः चर्चयिष्यते। सः द्विविधः पक्षः कः पश्यन्तु, अग्रे कथयति।
यस्मिन् उच्चारिते सति वर्णान्तराणाम् उच्चारणाभावः। नाम यस्मिन् उच्चारिते, यस्मिन् कस्मिन् उच्चारिते सति, यस्मिन् वर्णे उच्चारिते सति इत्यर्थः। वर्णान्तराणां नाम अन्येषां वर्णानाम् उच्चारणाभावः भवति। सः अन्त्यवर्णः अवसानसंज्ञकः इति अध्याहारेण विवरणं योज्यम् इति कथयति। नाम सत्यं भोः, नाम व्याख्यात्रा तत्र पूर्वं नाम ग्रन्थकारस्य सूत्रस्य उपस्थापनात् पूर्वं या पङ्क्तिः उक्ता, नाम यः सूत्रार्थः उक्तः, सः सूत्रार्थः कथं लभ्यते तत्र स्पष्टतां कुर्वन्नस्ति, स्पष्टतया कथयन्नस्ति। नाम अन्त्यः वर्णः अवसानसंज्ञकः अस्ति इति यद् मया पूर्वम् उक्तं, तत्र युक्तिः काचिद् वर्तते, युक्त्या एव तत् कथयन्नस्मि। अन्त्यवर्णः अवसानसंज्ञकः भवतु इति सूत्रे अथवा सूत्रार्थे न दृश्यते, अतः तत्र अनुक्तः विषयः मया अत्र उच्यमानः वर्तते, तथा न, परन्तु अत्र अध्याहारबलात् कश्चन विषयः अपेक्षितः वर्तते। अध्याहारो नाम तदेव यः विषयः साक्षात् उपस्थितः नास्ति, तस्य विषयस्य प्रसङ्गौचित्यानुसारं तस्य तत्र कल्पना कर्तव्या भवति। तस्य तत्र काचित् कल्पना अथवा तस्य उपस्थितिः इति किञ्चन चिन्तनं यत् क्रियते सः अध्याहारः इत्युच्यते। एवं खलु। अस्पष्ट विशेषण यदि कथयामि, अस्पष्टार्थस्य शब्दान्तरेण स्पष्टीकरणम् इति तर्कः अथवा ऊहः अध्याहारः इत्युच्यते। एवमेव अग्रेपि सर्वत्र भवद्भिः अवगन्तव्यम्। समीचीनं। एवं तर्हि अत्र किं कथयति, पुनः पङ्क्तिं पश्यन्तु। यस्मिन् उच्चारिते सति, यस्मिन् कस्मिन् उच्चारिते सति नाम यस्मिन् वर्णे उच्चारिते सति वर्णान्तराणाम् उच्चारणाभावः, अन्येषां वर्णानां सूत्राम् उच्चारणं न क्रियते, तस्य उच्चारण समनन्तरमेव अव्यवहितोत्तरकाले नाम कश्चन किञ्चन व्यवधानं मध्ये न अपेक्षितं, तस्य उच्चारणं कृतं तदनन्तरं साक्षात् तदनन्तरं यदि वर्णानाम् उच्चारणं कस्यचित् केषाञ्चन न क्रियमाणं वर्तते तर्हि कथयति उच्चारणभावः। तर्हि सः अन्त्यवर्णः अवसानसंज्ञकः इति अध्याहारेण विवरणं योज्यम्। किं विवरणं नाम सः अन्त्यवर्णः अवसानसंज्ञकः भवति। सः अन्त्यवर्णः नाम यस्मादनन्तरं सर्वथा वर्णाः न उच्चार्यमाणाः वर्तन्ते, साक्षात् तदनन्तरं नाम कस्यचित् वर्णस्य उच्चारणानन्तरं समनन्तरमेव यदि वर्णाः न उच्चार्यमाणाः वर्तन्ते तर्हि तत्र सः अन्त्यः वर्णः एव तत्र अवसानसंज्ञकः इति तत्र अध्याहारबलात् एतावद् विवरणं तत्र योजनीयं भवति सूत्रस्य स्पष्टतया अर्थज्ञानाय। किमर्थम् एवं रीत्या विवरणं योजनीयं तद् अग्रे कथयिष्यति, स्वयमेव कथयिष्यति। अग्रे आगच्छन्तु। यद्वा नाम अपरः अपि अस्ति अस्य अर्थः। कः? वर्णानाम् उच्चारणाभावः विरामः, तावदेव। यः अर्थः मूले उक्तः अस्ति नाम वर्णानाम् अभावः। वर्णानाम् अभावः नाम वर्णानाम् अभावो नाम वर्णानाम् उच्चारणाभावः। वर्णाः सन्ति, कथं सन्ति? उच्चार्यन्ते अतएव सन्ति खलु, न उच्चार्यन्ते तर्हि न सन्ति एव। शब्दः उच्चार्यते यदि अस्ति, न उच्चार्यते तर्हि नास्ति। यद्यपि शब्दः नित्यः, परन्तु सः दार्शनिकः विषयः दर्शनग्रन्थे चर्चयिष्यते, अथवा अत्रैव क्वचिदपेक्षा भविष्यति, अग्रे मध्ये प्रसङ्गः क्वचिदागमिष्यति, वक्ष्यते। वैयाकरणानां मते शब्दः नित्यः, परन्तु कीदृशः शब्दः नित्यः? शब्दस्य किं स्वरूपं नित्यं? तत्र अस्ति कश्चन पक्षः। भवतु, तं पक्षं सद्यः न स्पृशामः, किञ्चित् अत्र बीजम् आरोपितं भवतां बुद्धौ, तावदेव। अस्तु। यद्वा इत्यनेन नाम एवमपि सूत्रार्थः भवितुमर्हति। कः? वर्णानाम् उच्चारणाभावः विरामः, यच्च उपरि उक्तमेव। भावे घञ्, तत्र भावे घञ् वर्तते। पूर्वं तु पश्यन्तु, विरम्यते अस्मिन्निति विरामः, सामीपिके अधिकरणे घञ्, विरमणं क्रियायाः अभावः, तादृशव्युत्पत्तिम् आश्रित्य अर्थं कृतवान्। नाम
यत्र यस्मिन् वर्णे उच्चारिते सति साक्षात् वर्णान्तराणाम् उच्चारणभावः तर्हि सः अन्त्यः वर्णः अवसानसंज्ञकः भवति इत्युक्तं। तत्तादृशविरामशब्दस्य व्युत्पत्तिस्वीकारे अर्थः स्वीकृतः। इदानीं भावे घञ् यदा क्रियते तदा तु वर्णानाम् उच्चारणस्य अभावः विरामः तावदेव। अत्र विरामशब्दः घञ् प्रत्ययेन नाम भावार्थकघञ् प्रत्ययेन साधितः। भावार्थकघञ् प्रत्ययः अपि कृदन्तेषु पठिष्यते। नाम एतादृशः अर्थः अपि भावे घञं स्वीकृत्य अस्माभिः कर्तुं शक्यः इति अत्र अभिप्रायः भवतु। सः च नाम वर्णानाम् उच्चारणाभावः यः वर्तते विरामः भवति इति यदुक्तं सः विरामः किञ्चित् वर्णोच्चारणोत्तरकालिकः एव गृह्यते। नाम किमपि वर्णः कश्चन वर्णः उच्चारितः तस्मात् अनन्तरं यः कालः वर्तते यस्मिन् कालविशेषे केषाञ्चन वर्णानाम् उच्चारणस्य अभावः श्रूयमाणः वर्तते, अतः सा शून्यकालस्य अवस्था वर्णरहिता अवस्था विरामः अथवा अवसानम् इति कुतः कथयति व्याख्यानात्। समीचीनम्। अतः एतावत्पर्यन्तं विरामशब्दस्य प्रकारद्वयेन यः तावत् अर्थः अत्र उक्तः नाम तत्र विरामावसानमित्यस्य यः प्रकारद्वयेन सूत्रार्थः उक्तः। प्रथमः सूत्रार्थः कः? यद्वा वर्णानाम् उच्चारणाभावः विरामः इति द्वितीयः प्रकारः। प्रथमः प्रकारः कः उक्तः? यस्मिन् उच्चारिते सति वर्णान्तराणाम् उच्चारणाभावः सः अन्त्यवर्णः अवसानसंज्ञकः इति प्रथमः प्रकारः उक्तः खलु। एवं द्वितीयः यद्वा इत्यतः द्वितीयः उक्तः वर्णानाम् उच्चारणाभावः विरामः इति। समीचीनम्। इति पक्षद्वयं बुद्धौ स्थापयामः। तत्र कथयति अस्मिन् पक्षे नाम कस्मिन् पक्षे? द्वितीये पक्षे। नाम यः पक्षः यद्वा इत्यतः आरब्धः पक्षः ज्ञायते। अस्मिन् पक्षे किञ्चित् वर्णोच्चारणोत्तरं नाम कस्यचित् वर्णस्य उच्चारणं क्रियते, तदनन्तरं वर्णान्तराणाम् उच्चारणाभावः नाम अन्येषां वर्णानाम् उच्चारणस्य अभावः यस्मिन् काले वर्तते, एवं खलु, सः अभावः अवसानम् इति विवरणयोजना। नाम एवं रीत्या तत्र वाक्ययोजना अवगन्तव्या इति। समीचीनम्। अतः पक्षद्वयस्यापि स्पष्टतां कृतवान् एतावता। अग्रे कथयति तत्र प्रथमपक्षे इदानीं द्वितीये च पक्षे उदाहृत्य अपि दर्शयति। प्रथमपक्षः कः अस्ति? पुनः स्मर्तव्यः प्रथमपक्षः। गच्छन्तु उपरि किं कथयति? यस्मिन् उच्चारिते सति वर्णान्तराणाम् उच्चारणभावः सः अन्त्यः वर्णः अवसानसंज्ञकः इति यदुक्तं तत्र प्रथमपक्षे इति कथयति खरवसानयोः इत्यत्र खरिपरतः रेफस्य विसर्गः। समीचीनम्। नाम खरवसानेर्विसर्जनीयः इत्यनेन किं कथ्यते? नाम खरिपरतः रेफस्य विसर्गः भवति। एकम् उदाहरणं तस्य तत् सम्भवति। समीचीनम्। अवसाने तु रेफे स्थानिनीति योज्यम् इति। एवं खलु। तत्र खरवसानयोर्विसर्जनीयः इत्यत्र विषयद्वयं खलु उक्तं वर्तते। नाम रेफान्तस्य पदस्य खरिपरतः अवसाने च नाम रेफान्तं यत् पदं नाम तस्य सूत्रार्थः अत्र ज्ञातव्यः सम्यक्तया कस्य खरवसानयोर्विसर्जनीयः। ततः परम् अत्र पक्षद्वये अस्माभिः चिन्तनं कर्तुं शक्यते। किं कथ्यते? रेफान्तस्य पदस्य खरिपरतः नाम प्रत्याहारस्थः कश्चन वर्णः यदा परतः भवति तदा रेफान्तं यत् पदं भवति तस्य पदस्य अपि च अवसाने विद्यमानस्य रेफस्य विसर्जनीयः इति नाम विसर्गादेशः भवति इत्यर्थः। तत्र खरिपरतः उदाहरणं यथा वृक्षः आच्छादयति।
वृक्ष सु क्षन्तव्य वृक्षः छादयति आच्छादयति इति न वृक्षः छादयति वृक्षसु छादयति वृक्ष रु सुस्थाने सु इत्यस्य स अवशिष्यते तस्य ससजुषोरुः इत्यनेन रु वृक्षरु छादयति एवमेव रु इत्यस्य र अवशिष्यते वृक्ष र छादयति अत्र पश्यन्तु वृक्ष र रेफात् परः खर्वर्णः वर्तते छादयति एवं खलु छादयति इत्यस्य छकारः खरि अन्तर्भवति खप छठ थ छटतव चटतव जानन्ति एव भवन्तः अतः वृक्ष ऋ छादयति इत्यत्र रेफस्य खरिपरतः विसर्गः भवति कदा यदा अस्माभिः अत्र सन्धिः कर्तुम् इष्यते अग्रिममपि अत्र सन्धिकार्यं भवति विसर्गस्य सकारः भवति सकारस्य पुनश्चुत्वेन शकारः भवति वृक्षश्छादयति इति वस्तुतः समग्रं रूपं भवति यदि तु वयं पृथक् पृथक् लिखामः सन्धिं न कुर्मः वृक्षः इति पदं पृथक् छादयति इति पदं पृथक् तदा तु अवसानत्वादेव अत्र रेफस्य विसर्गः वक्तव्यः एवं किल अतः सन्धिविवक्षायां तु साक्षात् तत्र अग्रे खर् लभ्यते मध्ये तत्र अवसानता एव न वर्तते नाम विरामः एव नास्ति अतः खर् परतः लभ्यते इति कृत्वा तस्य स्थाने सन्धौ अत्र विसर्गः भवति पदान्ते तु उदाहरणं किं वृक्षः तावदेव अस्ति वृक्षः इत्येव अथवा वृक्षः अस्ति इत्येव पदान्ते विद्यमानस्य उदाहरणं समीचीनम् आं तर्हि अत्र किं कथयितुम् एषः इच्छति तत् पश्यन्तु तत्र वयम् अस्माभिः प्रथमपक्षमादाय विचारः क्रियमाणः अस्ति इति स्मरन्तु किं कथयति तत्र प्रथमपक्षे अपि च एषा पङ्क्तिः यदि अवगन्तव्या तर्हि प्रथमः पक्षः कः नाम सूत्रार्थः यः द्वेधा सूत्रार्थः यः कृतः तत्र प्रथमः पक्षः कः तदपि बुद्धौ स्थापनीयः तत् स्थापयित्वैव एषा पङ्क्तिः अवगन्तव्या इत्यर्थः कथयति तत्र प्रथमपक्षे खरवसानयोः इत्यत्र खरिपरतः रेफस्य विसर्गः नाम तस्य अर्थः उच्यमानः वर्तते नाम खरिपरतः रेफस्य विसर्गः भवति अस्माकं सम्बन्धः तु प्रथमपक्षस्य खरिपरतः नास्ति परन्तु अवसाने परतः यथा वयं विरामं अवसानं किं भवति इति पठन्तः स्मः वयं तद् अग्रे सम्बन्धः वर्तते किं कथयति अवसाने तु रेफे स्थानिनि इति योज्यं नाम अवसाने रेफे स्थानिनि एवं तत्र सूत्रार्थः कर्तव्यः यतः तत्र रेफः यः वर्तते सः एव अपसानसंज्ञकः वर्तते वस्तुतः प्रथमपक्षानुसारं पश्यन्तु किम् उक्तमासीत् यस्मिन् उच्चारिते सति वर्णान्तराणाम् उच्चारणभावः सः अन्त्यः वर्णः अवसानसंज्ञकः अस्ति वृक्षः इत्यत्र वृक्षसु वृक्षरु वृक्षर इत्यत्र एवं खलु रेफे उच्चारिते सति वर्णान्तराणाम् उच्चारणभावः अस्ति अतः सः अन्त्यः वर्णः अर्थात् रेफः इति अन्त्यः वर्णः एव अवसानसंज्ञकः इति कृत्वा तत्र सूत्रार्थः एवं कर्तव्यः कः खरवसानयोर्विसर्जनीयः इत्यत्र अवसानांशस्य सूत्रार्थः एवं कर्तव्यः कथं कर्तव्यः रेफे अवसाने स्थानिनि सति तस्य रेफस्य स्थाने विसर्गः भवति इत्यर्थः अतः अस्ति वृक्षः इति अन्ते तत्र रेफस्य विसर्गत्वं भवति इत्यर्थः तत्र कथयति नाम तत्र अवसानविषये एषः एतादृशः अर्थः कथमायाति नाम रेफे स्थानिनि सति इति यः अर्थः लब्धः सः अर्थः कथं लभ्यते यदा तत्र वयं सतिसप्तमीं स्वीकुर्मः सप्तमी एका भवति निमित्तसप्तमी एका भवति सतिसप्तमी नाम रेफे सति अवसाने रेफे सति इति अर्थः तत्र आगच्छति न तु रेफे परतः इति अर्थः आगच्छति अतः एवं अग्रे कथयन् अस्ति खरवसानयोः इति एकापि सप्तमी विषयभेदात् भिद्यते अस्य अर्थं कथयामि नाम भवद्भिः खरवसानयोः इति एकमेव पदं वर्तते तद् सप्तम्यन्तं पदं वर्तते सप्तमी विभक्तेः तत्र
एकवचनान्तं तत्पदं भवति, क्षन्तव्यं द्विवचनान्तं पदं भवति। तर्हि तत्र भवद्भिः एकः अर्थः तु स्वीक्रियते खरिपरतः, नाम खरवर्णः यदा परे भवति तदा रेफस्य किं भवति, कः भवति, विसर्गः भवति। परन्तु अवसाने इत्यस्य कः अर्थः स्वीक्रियते, अवसाने परतः इति, नाम प्रथमसूत्रार्थानुसारम् अवसाने परतः इति अर्थः न स्वीक्रियते, अपि तु अवसाने रेफे सति रेफस्य स्थाने किमपि भवति, नाम विसर्गः भवति इति अर्थः खलु स्वीक्रियते। अतः विषयभेदात् भिद्यते इत्यर्थः। नाम खरवसानयोः इत्यत्र सप्तमी एका एव, परन्तु खरि इत्यत्र निमित्तत्वमपेक्षितं, खरः निमित्तत्वमपेक्षितम्। अवसानम् इति तु अवसाने यः वर्तते तस्य एव तत्र नाम अन्ते यः वर्णः वर्तते तस्य एव तत्र अवसानत्वम् अपेक्षितम्, अवसानसंज्ञात्वम् अपेक्षितम्। अतः तस्मिन् रेफे स्थानिनि सति इति अर्थः आयाति, तस्य रेफस्य विसर्गः भवति इति। अतः एकापि सप्तमी अस्ति, तथापि अत्र उभयोः अपि निमित्तसप्तमीत्वं, नाम तस्मिन् इति निर्दिष्टे परिभाषा इति अग्रे परिभाषा पठिष्यते, तां परिभाषाम् आदाय अत्र निमित्तसप्तमीत्वम् उभयोः अपि न स्वीकर्तुं शक्यते। एका सप्तमी अत्र सतिसप्तमी वर्तते, अपरा सप्तमी अत्र निमित्तसप्तमी वर्तते। खरांशे निमित्तसप्तमीत्वं वर्तते, अवसानांशे सतिसप्तमीत्वं वर्तते इत्यर्थः। एवं खलु अग्रे कथयति, द्वितीयपक्षे तु अभावस्यापि बुद्धिकृतं परत्वं बोध्यं, नाम द्वितीयपक्षे अपि साधयितुं शक्यते। नाम अवसाने परे रेफस्य विसर्गः भवति, सः रेफः एव अवसानसंज्ञकः अस्ति इति वक्तव्यमिति नास्ति। यतः द्वितीयः पक्षः कः उक्तः उपरि पश्यन्तु, यद्वा इत्यतः यद्वा वर्णानाम् उच्चारणम् अभावः, वर्णानाम् उच्चारणाभावः विरामः इत्युक्तं खलु। अतः अस्तिवृक्षः इत्यत्र अस्तिवृक्ष ऋ इत्यवस्थायां तत्र रेफात् परः यः नाम अभावः वर्तते, नाम वर्णानां यः अभावः वर्तते तस्य बुद्धिकृतं परत्वं बोध्यं। यद्यपि अभावस्य स्वरूपं किमपि नास्ति, तथापि बुद्धौ तस्य अभावस्य तत्र परिकल्पनं कृत्वा सः अभावः एव परत्वेन ग्राह्यः। यदा तु अभावस्यापि बुद्धिकृतं परत्वम् अस्माभिः बोध्यते, तदा तस्यापि निमित्तत्वमेव आयाति, कस्य, अभावस्य। तर्हि तु उभयत्रापि समाना एव सप्तमी, का, निमित्तसप्तमी इत्यर्थः। समीचीनम्। अतः एते विषयाः अत्र व्याख्यायां विशिष्टाः चर्चिताः वर्तन्ते। व्याख्यायाः एकः पक्षः अपरः पक्षः इति यदि नावगतं तर्हि, नाम अत्र कश्चन अनपेक्षितान् विचारान् उक्तवान् सद्यः, यद्यपि अनपेक्षिताः न सन्ति, सर्वमपि तर्कयुक्तमेव वर्तते। तर्हि एतावत्तु अवश्यम् अवगच्छन्तु, खरिपरतः अभावे च परतः, नाम खरिपरतः अवसाने च परतः तत्र किमपि कार्यं भवति, यत् कार्यं केनापि सूत्रेण उक्तं भवति। कुत्र, खरवसानयोर्विसर्जनीयः इत्यत्र। अपि च विरामोवसानम् इत्यत्र भवन्तः अवसानम् एतदेव चिन्तयन्तु, यद्वर्णम् उच्चारितं किमपि तस्मात् परतः यदि किमपि नोच्चार्यमाणं वर्तते, नाम वर्णानाम् उच्चारणस्य अभावः यदि तस्मात् परः वर्तते, तद् अवसानं समाप्तं। तादृशे अर्थे स्वीकारे अपि सर्वविधस्यापि इष्टस्य तत्र सिद्धिः भविष्यति, तत्र नास्ति क्लेशः इति एतावान् विशेषः क्षन्तव्यः। विरामोवसानम् इति सूत्रस्थः वर्तते, अतः तत् सूत्रं भवन्तः विचारयन्तु। अस्मिन् पाठे तर्हि वयम् अत्रैव अस्य पाठस्य उपसंहरणं कुर्मः। अग्रिमपाठे अग्रिमं सूत्रमादाय उपस्थिताः भवामः। एवञ्च अद्यतनः एषः पाठः संज्ञाप्रकरणस्य 50 पाठः अत्रैव उपसंह्रियते, मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य वृत्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।